నారాయణీయం దశకం 18 జాతస్య ధ్రువకుల ఏవ తుంగకీర్తేః అంగస్య వ్యజనిసుతः సవేన నామ తద్దోష వ్యదితమతిః స రాజవర్యః త్వత్పాదే నిహితమనావనం గతోऽభూత్ పాపోऽపి క్షితితలపాలనాయ వేనః పౌరాద్యైరుపనిహితः కఠోరवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्ययं न्यरौत्सीत् सम्प्राप्ते हितकथनाय तापसौघे मत्तोऽन्यो भुवनपतिर्न कच्चनेति त्वन्निन्दावचनपरो मुनीश्वरैस्तैः शापाग्नौ शलभदशामनायिवेनः तन्नाशात् खलजनभीरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्ताघे परिमथिधा दथोरुदण्डात् दोर्दण्डे परिमतीते त्वमाविरासीत् विख्यातः पृदुरिता तापसोपदिष्टैः सूताद्यै परिणुतः भाविभूरिवीर्यः वेनार्त्या कबलिता सम्पदं दरिद्रीम् आक्रान्तं निजमधनुषा समामकार्षीः भूयस्तां निजकुलमुख्यवत्सयुक्तैः देवाद्यैः समुचितचारुभाजनेषु अन्नादीन्यभिलषितानि यानि तानि स्वच्छन्दं सुरभितनु मधुदुहस्त्वम् आत्मानं यजति मखैस्त्वयि त्रिधामन् आरब्धे सततमवाजि मेदयागे स्वर्धालुस्यतमकयेत्य नीचवेषो वृत्वा स्वं तव तनयात् पराजितोऽभूत् देवेन्द्रं मुहुरिति वाजिनं हरन्तं वह्नौतं मुनिवरमण्डले जुहूषौ रुन्धाने कमलभवे कत्रो समाप्तौ साक्षात् त्वं मधुरिपुमैक्षथा स्वयं स्वं तद्दत्तं वरमुपलभ्य भक्तिमेकां गङ्गान्ते विहितपदः कदापि देव सत्रस्तं मुनिनिवहं हितानि शंसन् ऐक्षिष्टासनकमुखान् मुनीन् पुरस्तात् विज्ञानं सनकमुखोदितं ददानः स्वात्मानं स्वयमगमो वनान्तसेवी तत्तादृक्पृदुवमुर्पुरीश सत्वरं मे रोगौघं प्रशमय वातगेहवासिन् नारायण अखिल गुरो भगवन्नमस्ते सर्वं श्रीकृष्णार्पणमस्तु।